किमुक्तं मया? न तान् लोकप्रसिद्धत्वात् कश्चित् तर्केण बाधते। तावदेव तत्र वक्तव्यमस्ति एतस्य। कारण लोकविरुद्धस्य कस्यापि स्थितिः न भवति। लोक अनुकूलस्य तत्र किमस्ति? लोके तत्र किमस्ति? श्रुति अनन्तरं स्मृति, श्रुतयः स्मृतयः च मोक्ष साधकानि भवन्ति। मोक्षार्थम् अथवा साक्षात्कारार्थं साधुमार्गम् उपदिशन्ति। साधुमार्गम् उपदिशन्ति। तत् अनादिकालेन तत् कार्यं चलति। अनादिकालेन तत् कार्यं चलति, परम्परया चलति तत् कार्यम्। इदानीम् आरब्धम् इति किमपि नास्ति। तर्हि अनादिकालेन तस्य अनुष्ठानं चलति। अनुष्ठानं चलति इति कृत्वा कदापि तत् स्थगितम् इत्यपि नास्ति। तर्हि तस्य वस्तुतः सर्वैः शिष्टैः अनुष्ठितानाम् आगमोक्तकार्याणां किं तर्केण बाधा न भवति इति आशयः। कारण एतत् सर्वं परम्परया चलति। एतत् लोकविरुद्धं यदस्ति तस्य स्थितिः न भवति। परन्तु किं भवति? तत्र यद् अस्ति लोकप्रसिद्धं, तद् लोकप्रसिद्धं यदस्ति तद् केनापि हेतुवातेन तस्य बाधा न भवति। तत्र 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 आगमानाम् उपरि तर्कस्य बाधा नास्ति इति आशयः। तत्र एतावदेव तस्य विषये वक्तव्यमस्ति। तावदुक्त्वा वयम् इदानीम् अग्रिमकारिकां प्रति गच्छामः। तर्हि धर्मस्य स्थापकाः ये पन्थानः सन्ति ते अव्यवच्छिन्नाः व्यवस्थिताः च भवन्ति। अनन्तरं लोकप्रसिद्धत्वात् तान् इत्युक्ते आगमान् कश्चित् तर्केण न बाधते। केनापि आगमप्रमाणानां तर्केण बाधां कर्तुं न शक्नोति। तस्य महत्त्वम् अस्ति इति एतस्य आशयः। एकवारं पठित्वा अग्रिमकारिकां प्रति गच्छामः। धर्मस्य चाव्यवच्छिन्नाः पन्थानो ये व्यवस्थिताः न तान् लोकप्रसिद्धत्वात् कश्चित् तर्केण बाधते। स्पष्टमस्ति चेत् अग्रे गच्छामः। अग्रिमा कारिका अवस्थादेशकालानां भेदात् भिन्नासु शक्तिषु भावानामनुमानेन प्रसिद्धिरति दुर्लभा। अवस्थादेशकालानां भेदात् भिन्नासु शक्तिषु भावानामनुमानेन प्रसिद्धिरति दुर्लभा। पश्यतु, तत्र एवमस्ति। आचार्यः किञ्चित् लौकिकं प्रतिपादयति। तत् कथं? यदा वयं पूर्वम् उक्तवन्तः, हेतुवादः नाम अनुमानस्य अथवा हेतुवादस्य तर्कस्य सर्वं समानार्थे।
हेतुवादः तर्कः अनुमानं सर्वं समानार्थकशब्दाः अपरं शब्दः आगमः इत्यादिकं समानार्थशब्दाः भवन्तः यदा अहं मध्ये मध्ये कदाचित् तर्कः इति वदामि कदाचित् हेतुवादः इति वदामि कदाचित् अनुमानम् इति वदामि तर्हि भवन्तः तत्र संशयं न अनुभवन्ति तत् एकस्मिन् अर्थे अस्ति अनुमानं हेतुवादः तर्कः एतत् सर्वम् अत्र समानार्थे प्रयुज्यते तर्हि हेतुवादस्य अथवा अनुमानस्य असाङ्गत्यं केवलं वैदिककार्येषु एव इति नास्ति लौकिककार्येषु अपि अनुमानस्य असाङ्गत्यम् अस्ति सर्वदा अनुमानं लौकिककार्येषु अपि न चलति इति आचार्यः अत्र किञ्चित् लौकिकं विषयं स्वीकृत्य प्रतिपादयति तदर्थं श्लोकः अवस्था देशकालानां भेदात् भिन्नासु शक्तिषु भावानाम् अनुमानेन प्रसिद्धिरतिदुर्लभा इति कारिका अवस्था देशकालानां भेदात् भिन्नासु शक्तिषु भावानाम् अनुमानेन प्रसिद्धिः अतिदुर्लभा इति पदच्छेदः अवस्था देशकालानां भेदात् भिन्नासु शक्तिषु भावानाम् अनुमानेन प्रसिद्धिः अतिदुर्लभा इति पदच्छेदः तत्र वयं पश्यामः भावानाम् भावानाम् इत्युक्ते पदार्थानाम् इति भावानाम् इत्युक्ते पदार्थानां शक्तिषु शक्तिषु इत्युक्ते तेषां गुणेषु पदार्थानां गुणेषु शक्तिषु अवस्था देश कालानां भेदात् तत्र स्वरूपभेदम् अवस्था देशभेदः अथवा स्थानभेदः कालभेदः कालभेदेन च अवस्था देश काल एतेषां भेदेन तत्र किं भवति भिन्नासु अनुमानेन तेषां प्रसिद्धिः अतिदुर्लभा एव इति अन्वयः कथमस्ति भावानां शक्तिषु अवस्था देशकालानां भेदात् भिन्नासु सतीषु अर्थात् तेषां शक्ति भिन्नासु सतीषु सति सप्तमी भिन्न शक्तिषु भिन्नासु सतीषु केन कारणेन अवस्था भेदेन देशभेदेन कालभेदेन च पदार्थानां गुणेषु किं भिन्नासु सतीषु किं न भवति तत्र अनुमानेन तेषां पदार्थानां प्रसिद्धिः स्वरूपज्ञानं प्रसिद्धिः नाम स्वरूपज्ञानं प्रसिद्धिः नाम अनुमितिः सस्य स्वरूपज्ञानं किं नास्ति अतिदुर्लभा एव अत्यन्तं दुर्लभा भवति अत्यन्तं दुर्लभा भवति अर्थात् एकस्य पदार्थस्य वा वस्तुनः वा स्वरूपम् अनुमानेन वक्तुं न शक्यते स्वरूपं कालः देशः एतेषां भेदानुसारं परिवर्तनानुसारं तत्र गुणेषु गुणाः अपि परिवर्तिताः भवन्ति इत्यर्थः पदार्थानां गुणेषु अपि अवस्था देशः कालः एतस्य अनुसारं भेदः भवितुमर्हति उदाहरणम् अवस्था विषये वदामः यदा बीजानि वयं वपामः बीजान् तर्हि ततः अंकुरः जायते इति प्रकृतिनियमः स्वभावः वयं जानीमः बीजान् वयं स्थापयामः बीजान् स्थापयति चेत् अंकुरः जायते इति तु सामान्यविषयः अस्ति परन्तु तद् सर्वकालेषु सर्वत्र तद् सर्वदा भवति वा न भवति सर्वदा न भवति
तत्र किमर्थं सर्वदा न भवति? तत्र एवम् अस्ति, यदा तद् सम्यक् पक्वं नास्ति, बीजः तस्य सम्यक् रूपेण पक्वता नास्ति, तर्हि अन्यथा तत्र मूषकादीनां वा स्पर्शः भवति, मूषिकाघ्रातं भवति, तेन कारणेन वा भवतु, तद् यदा स्थापयति तर्हि ततः अङ्कुरः न जायते। किमर्थं? तत्र अवस्थाभेदः। तत्र वयं वदामः, यदा बीजार्थं वपनाय वयं बीजान् स्थापितवन्तः, मूषकः आगत्य किञ्चित् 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 खादितवन्तः, पदार्थः अस्ति, भावः अस्ति, परन्तु मूषकाघ्राणनेन किं भवति? तस्य अङ्कुरजननसामर्थ्यं तु नश्यति। पूर्वम् अङ्कुरजननसामर्थ्यम् आसीत् तत्र, इदानीम् अङ्कुरजननत्वं नास्ति। तर्हि भवन्तः कथं वक्तुं शक्नुवन्ति सर्वेषामपि बीजानाम् अङ्कुरजननत्वम् अस्ति इति? तत्र अवस्था परिवर्तिता। अवस्था परिवर्तिता इत्युक्ते तत्र गुणे परिवर्तनं जातम्। अवस्था परिवर्तनेन गुणे परिवर्तनम् आगतम्। मूषकाघ्राणनेन वा भवतु, अन्यथा किं भवति? यदा केन भवति तत्र यदा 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 आवश्यकप्रमाणेन तस्य पक्वता नास्ति, तथापि तत्र अङ्कुरः न जायते, तथापि अङ्कुरः न जायते। तर्हि भवन्तः कथं वक्तुं शक्नुवन्ति इति प्रथमप्रश्नः। अग्रे पश्यतु, यदा यदा पिप्पली इति औषधमस्ति, पिप्पली इति औषधमस्ति, पिप्पली इति औषधस्य कथं भवति? तद् यदा शुष्कपिप्पली यदि खादति, शुष्का पिप्पली यदि खादति तर्हि त्रिदोषाणामपि शमनं भवति इति अस्ति। कथमस्ति? शुष्का पिप्पली यदि खादति त्रिदोषाणां शमनं भवति इति अस्ति। यदि तद् जलयुक्तं स्वीकरोति तर्हि किं भवति? तद् कफवर्धकं भवति। पिप्पली जलयुक्तं स्वीकरोति तर्हि किं भवति? आर्द्रं स्वीकरोति तर्हि तत् कफवर्धकं भवति। तर्हि भवतां पिप्पल्याः स्वभावः कः आसीत्? त्रिदोषशमनं। परन्तु यदा जलयुक्तम् अवस्थाभेदः जातः, अवस्थाभेदे त्रिदोषशमनं न भवति, कफवर्धकं भवति तत्। तर्हि अवस्थाभेदेन गुणभेदः जातः। तर्हि दोषशमनं नाम गुणः पिप्पली, तस्य शुष्कपिप्पली यदा जलांशेन अवस्थाभेदः भवति तर्हि तत्र किं जातं? तत्र तु गुणपरिवर्तनं जातम्। एवमेवं बीजानां विषये वा अन्यविषयेषु वा अवस्थाभेदेन पदार्थानां गुणभेदः भवति इति एकः विषयः। द्वितीयः विषयः किमस्ति? देशभेदः। वस्तुतः वयं जानीमः जलस्य लक्षणमस्ति शीतस्पर्शवत्वं। जलस्य लक्षणं नाम शीतस्पर्शवत्वं, शीतं जलं। परन्तु यदा हिमालयं गत्वा तत्रत्य जलं वयं स्पृशामः, तत्र जलस्य स्वभावः गुणः शीतः। परन्तु भवन्तः जल इव यदा यदा अग्निपर्वतादिकं भवति, यदा अग्निपर्वतादिकं तत्र विस्फुट्य ततः यद् जलरूपेण द्रवरूपेण यत् प्रवहति तस्य स्वभावः कीदृशः भवति? उष्णः भवति। वोल्कानोस् इति वयं वदामः, वोल्कानोस् इत्युक्ते अग्निपर्वतः, ततः अपि द्रवरूपेण एव प्रवहति। जलस्य स्वभावः द्रवः, तत्रापि द्रवरूपेण एव प्रवहति। यदा जलस्य शीतत्वम् अस्ति इति कृत्वा अग्निपर्वतात् यद् द्रवरूपेण निर्गच्छति तस्य शीतत्वम् अस्ति वा? एवं तद्विना यत्र अग्निकुण्डं भवति, यत्र कुत्रचित् पर्वतप्रदेशेषु अग्निकुण्डादिकं भवति, ततः उष्णजलम् आगच्छति। तर्हि तत्र पश्यतु, देशभेदेन हिमालये शीतं भवति, अग्निकुण्डे जलम् उष्णं भवति। अग्निपर्वतात् तत्र द्रवरूपं यदा आगच्छति तद् अत्युष्णं भवति। तर्हि देशभेदेन अपि गुणभेदः भवति इति एकः विषयः। तृतीयः विषयः अस्ति कालभेदेनापि भवति, कालभेदेनापि गुणभेदः भवति। यदा वयं पश्यामः तत्र यदा वयं भवन्तः जानन्ति, यदा भवन्तः हेमन्तकाले किञ्चित् शीतकालस्य आरम्भकाले हेमन्तकाले कूपजलं स्वीकृत्य स्नानं करोतु, किञ्चित् उष्णं भासेत।
हेमन्तकाले। उष्णकाले भवन्तः तदेव जलं स्वीकृत्य भवन्तः स्नानं कुर्वन्तु, शीतत्वम् अनुभवति। तर्हि जलं समानमस्ति। हेमन्तकाले कूपजलस्य उष्णत्वं, ग्रीष्मकाले कूपजलस्य शैत्यं। तर्हि कथं भवति? तत्र कालभेदेन अपि गुणभेदः भवति, कालभेदेनापि गुणभेदः भवति। तर्हि भवन्तः कथं वक्तुं शक्नुवन्ति एतस्य स्वभावः पदार्थस्य एषः एव अस्ति इति? तथा वक्तुं वयं, तथा तर्कं कर्तुं वयं न शक्नुमः। यदा वयं समुद्रे अथवा हिमालयप्रदेशे जलस्य स्वभावः शीतमिति कृत्वा यत्र अग्निपर्वतात् द्रवरूपेण यत् निर्गच्छति तद् गत्वा एतदपि शीतं स्यात् इति गत्वा हस्तेन स्वीकर्तुं शक्नोति वा? न शक्यते। उष्णकुण्डे अग्निकुण्डे यत् जलं भवति तद् उष्णं भवति, तद् गत्वा भवन्तः हस्ताभ्यां स्वीकर्तुं शक्नुवन्ति वा? न, जलस्य स्वभावः शीतः अस्ति। सो एतत् क्लियर् अस्ति। अवस्था देशकालानां किं भवति? भेदात् भिन्नासु शक्ति पदार्थेषु भिन्नासु भावानां शक्तिषु भिन्नासु भवति। तद् अनुमानेन किं न भवति? प्रसिद्धिः अति दुर्लभा इति। अनुमानेन, तस्य अनुमानकारणेन अत्र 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 एतस्य स्वभावः एषः, तर्हि तत्रापि एतस्य स्वभावः एवमेवं स्यात् इति अनुमानं कर्तुं वयं न शक्नुमः। अवस्थाभेदेनापि गुणपरिवर्तनं भवति, गुणभेदः भवति, देशभेदेनापि गुणभेदः भवति, कालभेदेनापि गुणभेदः भवति इति। तत्र अनुमानेन किं न भवति? प्रसिद्धिः। प्रसिद्धिः नाम अहं पूर्वमेव उक्तवान्, प्रसिद्धिः नाम अनुमितिः। अनुमितिः तत्र किं न भवति? तत्र अनुमितिः अतिदुर्लभा इति उक्तम्। अतिदुर्लभा इत्युक्ते असम्भवा इत्यर्थः। तर्हि वैदिकविषयेषु यथा तर्कः अनुमानेन वा हेतुवादेन वा तत्र वयं निर्णयं कर्तुं न शक्नुमः, तद्वत् लोके अपि लौकिकविषयेषु अपि पदार्थेषु अपि किं न भवति? तत्रापि भवन्तः किं भवति? अनुमानेन तत्र किं कर्तुं न शक्यते? अनुमानेन तत्र प्रसिद्धिः असम्भवा इति उक्तम्। तद् तावदेव अस्य एतस्य विवरणम् अस्ति, तावदेव वक्तव्यमस्ति। देशः, कालः, अवस्था एतेषां भेदानुसारं द्रव्याणां स्वभावे अपि भिन्नता दृश्यते। तस्मात् एतेषां स्वभावनिर्णयाय अनुमानस्य किं नास्ति? शक्तिः नास्ति इत्यर्थः। तावदेव वक्तव्यमस्ति। इदानीं श्लोकमेकं पठामि। अवस्थादेशकालानां भेदात् भिन्नासु शक्तिषु भावानामनुमानेन प्रसिद्धिरति दुर्लभा। एवं वयम् इदानीम् अत्र तिष्ठामः। इतोपि श्लोकद्वयम् एतस्मिन् विषये अग्रे अस्ति, तद् वयं बुधवासरस्य वर्गे पश्यामः। बुधवासरे किमपि भवतां कापि समस्या तु नास्ति खलु? यदा भवतां पोळा वा तादृशी किमपि तदा कापि समस्या अस्ति वा? तश्वः अस्ति इति मन्ये। तर्हि बुधवासरे वयं कुर्मः। अस्तु अस्तु। शुभरात्रि।